नमस्सर्वेभ्यः सुप्रभातं च। अथ भारतीये नाट्यशास्त्रे काकुस्वरविधानं नाम सप्तदशतमे अध्याये वाक्यविधानं शृणुमः। एवं भाषाविधानं तु मया प्रोक्तं द्विजोत्तमाः, पुनर्वाक्यविधानं तु लौकिकं सन्निबोधता। उत्तमैर्मध्यमैर्नीचैर्ये सम्भाष्या यथा नराः, समानोत्कृष्टहीनाश्च नाटके तान् निबोधता। देवानामपि ये देवाः महात्मानो महर्षयः, भगवन्निति ते वाच्या यास्तेषां योषितस्तथा। देवाश्च लिङ्गिनश्चैव नानाश्रुतधराश्च ये, भगवन्निति ते वाच्याः पुरुषैः स्त्रीभिरेव च। आर्येति ब्राह्मणं ब्रूयान् महाराजेति पार्थिवम्, उपाध्यायेति चाचार्यं वृद्धं तातेति चैव हि। नाम्ना राजेति वा वाच्या ब्राह्मणैस्तु नराधिपाः, तत्क्षाम्यं हि महीपालैर्यस्मात् पूज्या विजास्मृताः। ब्राह्मणैः सचिवो वाच्यो ह्यमात्य सचिवेति वा, शेषैरान्यैर्जज्ञैर्वाच्यो हीनैरार्येति नित्यशः। समे सम्भाषणं कार्यं येन नाम्ना ससक्नितः, हीनैः सपरिचारं तु नाम्ना सम्भाष्य उत्तमः। नियोगाधिकृता ये तु पुरुषा योषितस्तथा, कारुका शिल्पिनश्चैव सम्भाष्यास्ते तथैव हि। मान्यो भावेति वक्तव्यः किञ्चिदूनस्तु मारिषः, समानो हि वयस्येति हंहो हन्तेति वाधमः। आयुष्मन्निति वाच्यस्तु रथिसूतेन सर्वदा, तपस्वीति प्रशान्तस्तु साधु इति च शब्दते। स्वामीति युवराजस्तु कुमारो भर्तृदारकः, सौम्यः भद्रमुखेत्येवं हे पूर्वं चाधमं वदेत्। यद्यस्य कर्मशिल्पं वा विद्या वा जातिरेव वा, स तेन नाम्ना सम्भाष्यो नाटकादौ प्रयोक्तृभिः। वत्सपुत्रकथातेति नाम्ना गोत्रेण वा पुनः, वाच्यः शिष्यः सुतो वापि पित्रा वा गुरुणापि वा। सम्भाष्या शाक्यनिर्ग्रन्था भदन्तेति प्रयोक्तृभिः। आमन्त्रणैस्तु पाषण्डाः शेषा स्वसमयाश्रितैः। देवेति नृपतिर्वाच्यो भृत्वे प्रकृतिभिस्तथा, भट्टेति सार्वभौमस्तु नित्यं परिजनेन तु। ऋषिभिर्वाच्यो ह्यपत्यप्रत्ययेन वा, वयस्य राजन्निति वा भवेद्वाच्यो महीपतिः। विदूषकेन राज्ञी च चेडी च भवतीत्यपि, नाम्ना वयस्येत्यपि वा राज्ञा वाच्यो विदूषकः। सर्वस्त्रीभिः पतिर्वाच्य आर्यपुत्रेति यौवने, अन्यदा पुनरार्येति महाराजेति भूपतिः। आर्येति पूर्वजो भ्राता वाच्यः पुत्र इवानुजः। पुरुषाभाषणं ह्येवं कार्यं नाट्ये प्रयोक्तृभिः। पुनः स्त्रीणां प्रवक्ष्यामि यथा भाष्यास्तु नाटके। तपस्विन्यो देवताश्च वाच्या भगवतीति च, गुरुभार्या तु वक्तव्या स्थानीया भवतीति च। ग्राम्या भद्रेति वाच्या वै
वृद्धाम्बेति च नाटके। राजपत्न्यस्तु सम्भाष्याः सर्वाः परिजनेन वै, भट्टिनी स्वामिनी देवीत्येवं वै नाटके बुधैः। देवीति महिषी वाच्या राज्ञा परिजनेन च, भोगिन्यः परिशिष्टास्तु स्वामिन्य इति वा पुनः। कुमार्यश्चैव वक्तव्याः प्रेष्याभिर्भर्तृदारिका, स्वसेति भगिनी वाच्या वत्सेति च यवीयसी। ब्राह्मण्यार्येति वक्तव्या लिङ्गस्थावृतिनीचया, पत्नीचार्येति सम्भाष्या पितुर्नाम्ना सुतस्य वा। समानाभिस्तथा सख्यो हलाभाष्यः परस्परं, प्रेष्या हञ्चेति वक्तव्या स्त्रिया यादुत्तमा भवेत्। अज्जुकेति भवेद्वाच्या वेश्या परिजनेन तु, अप्तेति गणिका माता वाच्या परिजनेन हि। प्रियेति भार्या शृङ्गारे वाच्या राज्ञेतरेण वा, पुरोधसार्थवाहानां भार्या स्वार्येति सर्वदा। तल्लिङ्गार्थानि नामानि कार्याणि कविभिः सदा, औत्पत्तिकानि यानि स्युर् अप्रख्यातानि नाटके। ब्रह्मक्षत्रस्य नामानि गोत्रकर्मानुरूपतः, काव्ये कार्याणि कविभिः शर्मवर्मकृतानि च। दत्तप्रायाणि नामानि वणिजां तु प्रयोजयेत्, शौर्योदात्तानि नामानि तथा शूरेषु योजयेत्। विजयार्थानि नामानि राजस्त्रीणां तु नित्यशः, दत्तां मित्रां च सेनां च वेश्यानामनि योजयेत्। नानाकुसुमनामानः प्रेष्या कार्यास्तु नाटके, मङ्गलार्थानि नामानि चेडानामपि कारयेत्। गम्भीरार्थानि नामानि ह्युक्तमानां प्रयोजयेत्, यस्मान्नामानुसदृशं कर्म तेषां भविष्यति। जातिचेष्टानुरूपाणि शेषाणामपि योजयेत्, नामानि पुरुषाणां तु स्त्रीणां चोक्तानि तत्त्वतः। एवं नामविधानं तु कर्तव्यं कविभिः सदा। एवं भाषाविधानादि ज्ञात्वा सर्वमशेषतः, ततः पाठ्यं प्रयुञ्जेत षडलङ्कारसंयुतं। पाठ्यगुणानि इदानीं वक्ष्यामः। तद्यथा सप्तस्वराः, त्रीणि स्थानानि, चत्वारो वर्णाः, द्विविधा काकुः, षडलङ्काराः, षडङ्गानि इति। येषामिदानीं लक्षणानि अभिव्याख्यास्यामः। तत्र सप्तस्वरा नाम षड्जर्षभगान्धारमध्यमपञ्चमधैवतनिषादाः। त एते रसेष्टपपाद्याः यथा हास्यशृङ्गारयोः कार्यौ स्वरौ मध्यमपञ्चमौ, षड्जर्षभौ तथा चैव वीररौद्राद्भुतेष्वथ। गान्धारश्च निषादश्च कर्तव्यौ करुणे रसे, धैवतश्चैव कर्तव्यो बीभत्से सभयानके। त्रीणि स्थानानि उरः कण्ठः शिरः इति। भवति छात्रश्लोकः। शारीर्यामथ वीणायां स्थानेभ्य एव तु, उरसः शिरसः कण्ठात् स्वरः काकुः प्रवर्तते। आभाषणं च दूरस्थे शिरसा सम्प्रयोजयेत्, नादिदूरे च कण्ठेन ह्युरसा चैव पार्श्वतः। उरसोदाहृतं वाक्यं शिरसा दीपयेद्बुधः, कण्ठेन शमनं कुर्यात् पाठ्ययोगेषु सर्वदा।
उदात्तश्च अनुदात्तश्च स्वरितः कम्पितस्तथा वर्णाश्चत्वार एव स्युः पाठ्ययोगे तपोधनाः तत्र हास्यशृङ्गारयोः स्वरितोदात्तैर्वर्णैः पाठ्यम् उपपाद्यं वीररौद्राद्भुतेषु उदात्तकम्पितैः करुणबीभत्सभयानकेषु अनुदात्तस्वरितकम्पितैरिति। द्विविधा काकुः साकाङ्क्षा निराकाङ्क्षा चेति वाक्यस्य साकाङ्क्षा निराकाङ्क्षत्वात् अनियुक्तार्थकं वाक्यं साकाङ्क्षमति इति संज्ञितं नियुक्तार्थं तु यद्वाक्यं निराकाङ्क्षं तदुच्यते। तत्र साकाङ्क्षं नाम तारादिमन्त्रान्तमनियुक्तार्थम् अनित्यादितवर्णालङ्कारं कण्ठोरस्थानगतम् निराकाङ्क्षं नाम नियुक्तार्थं नित्यादितवर्णालङ्कारं शिरस्थानगतं मन्त्रादितारान्तम् इति। उच्चो दीप्तश्च मन्त्रश्च नीचो द्रुतविलम्बितौ पाठ्यस्येते ह्यलङ्कारा लक्षणश्च निबोधत। उच्चो नाम शिरस्थानगतस्तारस्वराः स च दूरस्थाभाषणविस्मयोत्तरोत्तरसञ्जल्प दूराह्वानत्रासनाबाधाद्येषु। दीप्तो नाम शिरस्थानगतस्तारतरः स च आक्षेपकलहविवाद अमर्षोत्कृष्टा कृष्टधर्षणक्रोधशौर्यदर्पतीक्ष्णरूक्षाभिधान निर्भर्सनाक्रन्दिदादिषु। मन्त्रो नाम उरस्थानगतो मन्त्रस्वरः स च निर्वेदग्लानिशङ्का चिन्ता औत्सुक्य दैन्यव्याधिगाढशस्त्रक्षतमूर्च्छामद गुह्यार्थवचनादिषु। नीचो नाम उरस्थाननस्थो मन्त्रतरः स च स्वभावा भाषणव्याधिशमश्रमार्थ त्रस्तपतितमूर्च्छितादिषु। द्रुतो नाम कण्ठगतः स च त्वरितः लल्लनमन्मनभयशीतज्वरत्रस्तायस्त अत्यैककार्यावेदनादिषु। विलम्बितो नाम कण्ठस्थानगतस्त्वनुमन्त्रः स च शृङ्गारकरुणवितर्कितविचारामर्ष असूयिताव्यक्तार्थ प्रवादलज्जा चिन्तादर्चन विस्मयदोषानुकीर्तन दीर्घरोगनिपीडनादिषु। अत्र आनुवंश्याः श्लोका भवन्ति। उत्तरोत्तरसञ्जल्पपरुषाक्षेपणेषु च तीक्ष्णरूक्षाभिनय आवेगक्रन्दिते तथा परोक्षस्य समाह्वाने तर्जने त्रासने तथा दूरस्थाभाषणे चैव तथा निर्भत्सनेषु च भावेष्वेदेषु नित्यं हि नानारससमाश्रया उच्चादीप्ता धृता चैव कागुःकार्या प्रयोक्तृभिः व्याधिते च ज्वरार्ते च शोके च क्षुत्पिपासिते नियमस्थे वितर्के च गाढशस्त्रक्षतेषु च गुह्यार्थवचने चैव चिन्तयां तपसि स्थिते मन्त्रानीजा च कर्तव्या कागुर्नाट्यप्रयोक्तृभिः लल्ले च मन्मने चैव भयार्ते शितविप्लुते मन्त्रादृता च कर्तव्या कागुर्नाट्यप्रयोक्तृभिः इष्टानिष्टश्रुते तथा इष्टार्थख्यापने चैव चिन्ताध्याने तथैव च दृष्टनष्टानुसरण इष्टानिष्टश्रुते तथा इष्टार्थख्यापने चैव चिन्ताध्याने तथैव च उन्मादे असूयिते चैव उपालम्भे तथैव च अव्यक्तार्थप्रवादे च कथायोगे तथैव च
उत्तरोत्तरसञ्जल्पे कार्ये दिशयसंयुते पीडिते व्याधिते क्रोधे दुःखे शोके तथैव च विस्मयामर्षयोश्चैव प्रहर्षे परिदेविते विलम्बिता च दीप्ता च कागुर्मन्त्रा च वै भवेत् लघ्वक्षरप्रायकृते गुर्वक्षरकृते तथा उच्चादीप्ता च कर्तव्या कागुस्तत्र प्रयोक्तृभिः यानि सौम्यार्थयुक्तानि सुखभावकृतानि च मन्त्रा विलम्बिता चैव तत्र कागुर्विधीयते यानि स्युस्तीक्ष्णरूक्षाणि दीप्ता चोच्चा च तेष्वपि एवं नानाश्रयोपेतं पाठ्यं योज्यं प्रयोक्तृभिः हास्यशृङ्गारकरुणेष्विष्टा काकुर्विलम्बिता वीररौद्राद्भुतेषु च दीप्ता वापि प्रशस्यते भयानके स बीभत्से द्रुता नीचा च कीर्तिता एवं भावरसोपेता काकुर्योजा प्रयोक्तृभिः अथ अङ्गानि षट् विच्छेदो अर्पणं विसर्गो अनुबन्धो दीपनं प्रशमनम् इति तत्र विच्छेदो नाम विरामः अर्पणं नाम लीलायमानमधुरवल्गुना स्वरेण पूरयते वरङ्गं यत् पाठ्यते विसर्गो नाम यत् पठ्यते विसर्गो नाम वाक्यन्यासः अनुबन्धो नाम पदान्तरेषु अविच्छेदः अनुच्छ्वसनं वा दीपनं नाम त्रिस्थानशोभिवर्धमानस्वरं च प्रशमनं नाम तारगतानां स्वराणाम् अवैश्वर्येणावतारणम् इति एषां च रसगतः प्रयोगः तत्र हास्यशृङ्गारयोरर्पणविच्छेददीपनप्रशमनयुक्तं पाठ्यं कार्यं दीपनप्रशमनयुक्तं करुणे विच्छेदप्रशमनदीपनानुबन्ध बहुलं वीररौद्राद्भुतेषु विसर्गविच्छेदयुक्तं बीभत्सभयानकयोरिति सर्वेषामप्येषां मन्त्रमध्यतारकृतः प्रयोगस्त्रिस्थानगतः तत्र दूरस्था भाषणे तारं शिरसा नातिदूरे मध्यं कण्ठेन पार्श्वतो मन्त्रमुरसा प्रयोजयेत् पाठ्यमिति मन्त्रात् तारं न गच्छेत् ताराद्वा मन्त्रम् एषां च धृतमध्यविलम्बितास्त्रयो लया रसेषु उपपाद्याः तत्र हास्यशृङ्गारयोर्मध्यलयः करुणे विलम्बितो वीररौद्राद्भुतबीभत्सभयानकेषु धृत इति अथ विरामः अर्थसमाप्तौ कार्यवशात् न छन्दोवशात् कस्मात् भृश्यन्ते हि एकदद्वित्रिचतुरक्षरा विरामाः यथा किं गच्छ मा विश सुदुर्जन वारितोऽसि कार्यं त्वया न मम सर्वजनोपभुक्तं सूजासु चाङ्गुरगतेऽत्र तथोपचारेष्वल्पाक्षराणि हि पदानि भवन्ति कार्ये एवं विरामे प्रयन्तोऽनुष्ठेयः कस्मात् विरामो अर्थानुदर्शको भवति अत्र श्लोकः विरामेषु प्रयत्नो हि नित्यं कार्यः प्रयोक्तृभिः कस्मादभिनयो ह्यस्मिन् अर्थापेक्षीयतस्थितः यत्र व्यग्रावुभौ हस्तौ तत्र भ्रष्टिसमन्वितः वाजिकाभिनयः कार्यो विरामैरर्थदर्शकैः प्रायो वीरे च रौद्रे च करौ प्रहरणाकुलौ बीभत्से कुत्सितत्वाच्च भवदः कुञ्चितौ करौ हास्ये चोद्देशमात्रेण करुणे च प्रलम्बितौ अद्भुते विस्मयास्तब्धौ भया चैव भयानके एवमादिषु चान्येषु प्रविचारेषु हस्तयोः अलङ्कारविरामाभ्यां साध्यते ह्यर्थनिश्चयः ये विरामस्मृतावृत्ते तेष्वलङ्कार इष्यते समाप्त्यर्थे पदे वापि तथा प्राणवशेन वा पदवर्णसमासे च द्रुते बह्वर्थसङ्कटे कार्यो विरामः पादान्ते तथा प्राणवशेन वा शेषमर्थवशेनैव विरामं सम्प्रयोजयेत् तत्र च भावगतानि रसगतानि च
कृष्याक्षराणि बोधव्यानि। तद्यथा एकार उकार संयुक्तम् ऐकार उकार संयुतं व्यञ्जनं तद्भवेद् दीर्घं कृष्यं तत्तु विधीयते। विषादे च वितर्के च प्रश्ने धामर्ष एव च कालकालप्रमाणेन पाठ्यं कार्यं प्रयोक्तृभिः शेषाणामर्थयोगेन विरामे विरमेदिह। एकद्वित्रिचतुः पञ्च षट्कलं च विलम्बितं विलम्बिते विरामे हि सदा गुर्वक्षरं भवेत्। षण्णां कलानां परतो विलम्बो न विधीयते अथवा कारणोपेतं प्रयोगः कार्य एव च। समीक्ष्य वृत्ते कर्तव्यो विरामो रसभावतः। ये विरामा स्मृताः पाठ्ये वृत्तपातसमुद्भवा उत्क्रम्याभिक्रमं तज्ञे कार्यास्तीर्थवशानुगाः। नाभशब्दं पठेत्तज्ञो भिन्नवृत्तं न चैव हि विश्रमेन्नाविरामेषु दैन्ये काकुं न दीपयेत्। वर्जितं काव्यदोषैस्तु लक्षणाढ्यं गुणान्वितं स्वरालङ्कारसंयुक्तं पठेत् पाठ्यं यथाविधि। अलङ्कारा विरामाश्च ये पाठ्ये संस्कृते स्मृताः त एव सर्वे कर्तव्या स्त्रीणां पाठे त्वसंस्कृते। एवमेतत्स्वरयुतं कलाताललयान्वितं दशरूपविधाने तु योज्यं पाठ्यं प्रयोक्तृभिः। उक्तं काकुविधानं तु यथावदनुपूर्वशः अत ऊर्ध्वं प्रवक्ष्यामि दशरूपविकल्पनम्। इति भारतीये नाट्यशास्त्रे काकुस्वरविधानं नाम 17तम अध्यायः समाप्तः। धन्यवादः।